ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ మాత్రే నమః శ్రీ దత్తాత్రేయ స్తోత్రం శ్రీ గురుదత్త జయ గురుదత్త మహర్షికి పుత్రుడిగా త్రిమూర్తుల అంశతో జన్మించినవాడు శ్రీ దత్తాత్రేయుడు స్మరించినంత మాత్రాన కోరికలు తీర్చి స్వామిగా పేరు పొందాడు శ్రీ మహర్షిచే రచించబడిన ఈ స్తోత్రం పఠించిన లేదా విన్న సంతానం లేని వారికి సత్సంతానం ధనధాన్య వృత్తి కలుగుతుంది సర్వసంపదలు సిద్ధిస్తాయి రోగ భయం ఉండదు దీర్ఘ కూడా ప్రాప్తిస్తుందని పెద్దలు చెప్తున్నారు శుభమస్తు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ श्रीदत्तात्रेयस्तोत्रं बालार्कप्रभमिन्दनीलजटिलं भस्माङ्गराघोज्वलं शान्तं नादविलीनचित्तपवनं शार्दूलचर्माम्बरं ब्रह्मघ्नैः सनकादिभिः परिवृतं सिद्धैः समाराधितम् आत्रेयं समुपास्महे हृदि मुदा ध्येयं सदा योगिभिः दिगम्बरं भस्मविलेपिताङ्गं चक्रं त्रिशूलं डमरुं गदां च पद्मासनस्थं शशसूर्यनेत्रं दत्तात्रेयं ध्येयमभीष्टसिद्धै ॐ नमः श्रीगुरुं दत्तं दत्तदेवं जगद्गुरुं निष्कलं निर्गुणं वन्दे दत्तात्रेयं नमाम्यहं ब्रह्मलोकेश भूतेश शङ्खचक्रगदाधरं पाणिपातधरं देवं दत्तात्रेयं नमाम्यहं सुरेशवन्दितं देवं त्रैलोक्यलोकवन्दितं हरिहरात्मकं देवं दत्तात्रेयं नमाम्यहं निर्मलं नीलवर्णं च सुन्दरं श्यामशोभितं सुलोचनं विशालाक्षं दत्तात्रेयं नमाम्यहम् त्रिशूलं डमरुम्मालां जटामुकुटमण्डितं मण्डितं मण्डितं कुण्डलं कर्णे दत्तात्रेयं नमाम्यहं विभूतिभूषितदेहं हारकेयूरशोभितम् अनन्तप्रणवाकारं दत्तात्रेयं नमाम्यहं प्रसन्नवदनं देवं भुक्तिमुक्तिप्रदायकं जनार्दनं जगत्राणम् दत्तात्रेयं नमाम्यहं राजराजं मिताचारं कार्तवीर्यवरप्रदं सुभद्रं भद्रकल्याणं दत्तात्रेयं नमाम्यहम् अनसूयाप्रियकरम् अत्रिपुत्रं सुरेश्वरं विख्यातयोगिनां मोक्षं दत्तात्रेयं नमाम्यहं दिगम्बरतनुं श्रेष्ठं ब्रह्मचर्यप्रतिस्थितम् हंसं हंसात्मकं नित्यं दत्तात्रेयं नमाम्यहं कदा योगी कदा भोगी बाललीलाविनोदकः दशनैः रत्नसङ्काशैः दत्तात्रेयं नमाम्यहं भूतपादा बवत्रा सह गृहपीडा तथैव च दरिद्रवसनध्वंसी दत्तात्रेयं नमाम्यहम् चतुर्दश्यां बुधवारे जन्ममार्गशिरे शुभे तारकं विपुलं वन्दे दत्तात्रेयं नमाम्यहम् रक्तोत्पलदलपादं सर्वतीर्थसमुद्भवं वन्दितं योगिभिः सर्वैः दत्तात्रेयं नमाम्यहम् ज्ञानदाता प्रभुः साक्षाद्गतिर्मोक्षप्रदायकः आत्मभूरेश्वरः कृष्णः दत्तात्रेयं नमाम्यहं भृगुविरचितमिदं दत्तपारायणान्वितं साक्षाद् दत्ताद्वयं ब्रह्मा दत्तात्रेयं नमाम्यहं प्राणिनां सर्वजन्तूनां कर्मपाशप्रभञ्जनं दत्तात्रेयगुरुस्तोत्रं सर्वान् कामान् अवाप्नुयात् अपुत्रो लभते पुत्रं धनधान्यसमन्वितः राजमान्यो भवेल्लक्ष्मीमप्राप्यं प्राप्नुया नरः त्रिसन्ध्यं जपमानस्तु दत्तात्रेयस्तुतिं सदा तस्य रोगभयं नास्ति दीर्घायुर्विजयी भवेत् ब्रह्मराक्षसाः स्तोत्रस्य श्रुतमात्रेण गच्छन्त्यत्र न संशयः एतद्विंशतिश्लोकानामावृत्तिं कुरुविंशतिं तश्चावृत्तिसहस्रेण दर्शनं नात्र संशयः इति श्रीभृगुविरचितं श्रीदत्तात्रेयस्तोत्रं यदक्षरपदभ्रष्टं मात्रा हीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते सर्वं श्रीकृष्णार्पणमस्तु